चतुर्थस्कन्धः अथैकोनविंशोऽध्यायः 19th chapter मैत्रेय उवाच अथा दीक्षतराजा तु अयमेधशतेन सह ब्रह्मावर्ते मनुक्षेत्रे यत्र प्राची सरस्वती तदभिप्रेत्य भगवान् कर्मातिशयमात्मनः ततः क्रतुर्नवमृषे ऋतोर्यज्ञमहोत्सवम् यत्र यज्ञपतिः साक्षात् भगवान् हरिरीश्वरः स भूयत सर्वात्मा सर्वलोकगुरुः प्रभुः अन्वितो ब्रह्मशर्वाभ्याम् लोकपालैः सहानुगैः उपगीयमानो गन्धर्वैः मुनिभिश्चाप्सरो गणैः सिद्धा विद्याधरा दैत्या मानवा गुह्यकादयः नन्दनन्दः प्रमुखाः पार्षद प्रवरा हरेः कपिलो नारदो दत्तः योगेशासनकादयः तम् अन्वीयुर्भागवता एतत्सेवनो
सुखाः यत्र धर्मदुघा भूमिः सर्वकामदुघा सती दोग्धिस्माभीप्सितान् अर्थान् यजमानस्य भारत सर्वरसानद्यः क्षीरदध्यन्न गोरसान् सरवो भूरिवश्मानः ग्रासूयन्तमधुच्युतः सिन्धवो रत्ननिकरा निरयोनं चतुर्विधम् उपायनम् उपाजगृहो सर्वे लोका सपालकाः इति चादोक्षजेशस्य रथोस्तु परमोदयम् असूयन् भगवानिन्द्रः प्रतिघातमचीकरत् करवेणाश्वमेधेन यजमाने यजुष्पतिम् सैन्ये यज्ञपशुं स्पर्धन् अपोवाहति रोहितः तम् अत्रे भगवानैक्षत्तु परमानं विहाय सा आमुक्तमिव पाखण्डम् यो धर्मे धर्मविभ्रमः
चोदितो हन्तुम् ऋतुपुत्रो महारथः अन्वधावत संक्रुद्धः तिष्ठतिष्ठेति चाब्रवीत् तं तादृशा कृतिं वीक्ष्य मेने धर्मं शरीरिणम् जटिलं भस्मनाच्छन्नम् तस्मै बाणं न मुञ्चति वदानिवृत्तं तं भूयः अन्तवेत्रिरचोदयत् यहि यज्ञहनं तात महेन्द्रं विबुधादमम् वदानिवृत्तं तं भूयः एवं वैन्यसुतः प्रोक्तस्तु अरमानं विहाय सा अन्वद्रवद् अभिक्रुद्धः रावणं गृध्रराडिव अश्वं रूपं च तद्धित्वा तस्मा अन्तर्हितस्वराट् वीरस्व पशुमादाय पितुर्यज्ञमुपेयिवान् तत्तस्य चाद्भुतं कर्म विचक्ष्य परमर्षयः नामधेयं ददुस्तस्मै विदिताश्व इति प्रभो उपसृज्य तमस्तीव्रम् जहाराश्वं पुनर्हरिः चालय
युपतश्छन्नः हिरण्यरशनं विभुः अत्रिसन्दर्शयामास वरबालं विहाय सा कपालखट्वाङ्गधरम् वीरो नैनम् अबाधत अत्रिनाचोदितस्तस्मै सन्दधे विशिखं वृषा ओष्वं रूपं च तद्धित्वा दत्तावन्तर्हितस्वराट् वीरश्चाश्वमुपादाय पितृयज्ञमथा व्रजत् तदवध्यं हरे रूपम् जगृहुर्ज्ञानदुर्बलाः यानि रूपाणि जगृहे इन्द्रो हयशिः श्रया तानि पापस्य खण्डानि लिङ्गं खण्डनिहोच्यते एवमिन्द्रे हरत्यश्वम् वैन्ययज्ञजिघांसया तद्गृहीतविशिष्टेषु आखण्डेषु बतृणाम् धर्म इत्युपधर्मेषु नग्नरक्तपटादिषु प्रायेण सज्जते भ्रान्त्या शेषलेषु च वाग्दिषु तदभिज्ञाय भगवान्
पराक्रमः इन्द्राय तु कृतो कुपितो बाणम् आदत्तोऽध्यतकार्मुकः तदभिज्ञाय भगवान् प्रजापतिपराक्रमः इन्द्राय कपिलो बाणम् तं ऋत्विजः शक्रवदाभिसन्धितम् विचक्ष्य दुष्प्रेक्ष्यमसह्यरंहसम् निवारयामासुरहो महामते न युज्यते तान्यवध प्रचोदितात् वयं मरुत्वन्तमिहार्थनाशनम् वयामहे त्वच्छ्रवसाः तत्विषम् अयातयामोपहवैरनन्तरम् प्रसह्य राजञ्जुषवामते हितम् विद्यामन्व्यक्रतुपतिम् विदुरातिरित्विजोरुषा ऋग्हस्ता जुह्वतो भेद्य स्वयंभू प्रत्यशेघत नवध्यो भवतामिन्द्रः यद्यज्ञो भगवत्तनु यं जिघांसत यज्ञेन यस्येष्टास्तनवः सुराः तदिदं पश्यत महत् निर्मव्यतिकरं द्विजाः इन्द्रेणानुष्ठितं राज्ञः कर्मैतद्विजिघांसत कीर्ते पृतोर्भूयात् तर्हि कोणशतक्रतुः
अलन्ते क्रतुभिस्पिष्टैः भगवान् मोक्षधर्मवित् नैवात्मने महेन्द्राय रोषमाहर्तुमर्हसि उभावपि हि भद्रं ते उत्तमश्लोकविग्रहौ अस्मिन् महाराज कृतास्पचिन्ताम् निशामयास्मद्वच आदृतात्मा यध्यायतो दैवहतं कर्तुम् मनोतिरुष्टं विशते तमोन्धम् क्रतुर्विलपतामीश देवेषु दुरवग्रहः निर्मज्जति करो यत्र आखण्डैरिन्द्रनिर्मितैः योगिरिन्द्रोपसंसृष्टैः आखण्डैर्हारिभिर्जनम् क्रियमाणं विचक्ष्वैनम् यस्ते यज्ञदृगश्वमुत् भवान् परित्रातुमिहावतीर्णो धर्मं जनानां समयानुरूपम् तेनापचारादवलुप्तमध्य तद्भेहतो विष्णुकलासि वैन्य सत्वं विमृश्यास्व भवं प्रजापते संकल्प
सन्दर्पणं विश्वसृजापि पीप्रिः ऐन्द्रीं क्षमायाम् उपधर्ममातरम् प्रचण्डपाखण्डपथं प्रभो जहि मैत्रेय उवाच इत्थं स लोकगुरुणा समादिष्टो विशाम्पतिः तथा च कृत्वा वात्सल्यम् अघोनापि च सञ्झदे ताववृतस्थानाय इतवे भूरि कर्मणे वराददुस्ते वरदा एतद्बर्हिषि तर्पिताः विप्रासत्याशिषत्तुष्टाः श्रद्धया लब्धदक्षिणाः आशिषो युयुजुक्षप्तः आदिराजाय सत्कृताः त्वया हूता महाबाहो सर्व एव समागताः पूजिता दानमानाभ्याम् पितृदेवर्षि मानवाः